वार्ताः विस्तरेण IIT बोम्बे द्वारा समायोजितम् IITB सेंटर फॉर संस्कृत लर्निंग इत्यस्य ऋतं 26-उत्तर-द्विसहस्रतमवर्षस्य संस्कृत महोत्सवं भावुकपूर्वं सम्पन्नं जातम्। मुम्बई नगरे स्थितम् इंडियन इंस्टीट्यूट ऑफ टेक्नोलॉजी बोम्बे संस्थायाः सेंटर फॉर संस्कृत लर्निंग इत्यस्य कार्यक्रमे 21 विभिन्ननगरेभ्यः संस्कृतप्रेमिणः छात्राः विद्वज्जनाः च सहभागिनः आसन्। उद्घाटनसत्रे CSL संस्थायाः नूतन लोगो विमोचनं कृत्वा संक्षिप्तं विवेचनं प्रस्तुतम्। लेखिका श्री गणत्रयाय तथा विद्वान् श्री हरि गोकर्णकरस्य च ग्रन्थयोः विमोचनं कृतो। श्री हरि इत्यस्य वक्तव्यं सम्पन्नं। ततः इंडियात्रा संस्थया संस्कृत प्रश्नोत्तरी कार्यक्रमः, भगवद्गीता अन्ताक्षरी कार्यक्रमः, विद्युत् सदस्यैः अक्षरश्लोक प्रतियोगिता च निर्णीता। सायंकालीन सत्रे धन्यो गृहस्थाश्रमः इति संस्कृतं नाटकं सुश्री असावरी फड्के इत्यस्याः नृत्यप्रस्तुति, ज्ञानकुल गुरुकुल छात्राणां गायनं, श्रीहरिमहोदयस्य सङ्गीतप्रस्तुतिः च सम्पन्नम्। अवसरे अस्मिन् आमी गणत्रय नारायणदत्त मिश्र, प्रोफेसर गणेश रामकृष्ण, प्रोफेसर नीरजा कुंभकर्ण, प्रोफेसर जयदीप जोशी, डॉक्टर AS प्रसादः, हरिकुमार मेनोन, IITB कुलसचिवः डॉक्टर गणेश भोरकडे च उपस्थिताः आसन्। कार्यक्रमस्य प्रारम्भः पञ्जीकरणेन, किट् वितरणेन, ग्रन्थ प्रदर्शनेन, ततः दीपप्रोज्वलनं, वेदमन्त्र उच्चारणं, सरस्वती वन्दनां च कृत्वा औपचारिकरीत्या समभवत्। उद्घाटनसत्रे CSL संस्थायाः नूतन लोगो विमोचनं कृत्वा संक्षिप्तं विवेचनं प्रस्तुतम्। अस्मिन्नेव सत्रे लेखिका श्री आमी गणत्र महोदया तथा विद्वान् श्रीमन् श्रीहरि गोकर्णकर महोदयस्य ग्रन्थयोः विमोचनम् अभवत्। तदनन्तरं SP संस्कृत स्टुडियो इत्यस्य आधिकारिक टी-शर्ट् वस्त्राणां विमोचनमपि कृतम्। अनन्तरं श्रीहरिमहोदयस्य वक्तव्यं सम्पन्नं। ततः इंडियात्रा संस्थया संस्कृतप्रश्नोत्तरी कार्यक्रमः आयोजितः। सांस्कृतिकप्रस्तुतिषु प्रिषा ठक्कर तथा ईशान गोड्से इत्येताभ्यां संस्कृत भारुड प्रस्तुतिः अपि अतीव सरसतया दर्शिता। द्वितीयसत्रे प्रख्यात विद्वान् श्रीमन् नारायणदत्त मिश्र महोदयस्य व्याख्यानम् अभवत्। ततः श्रीमती नन्दा ठक्कर महोदयया बालविद्यार्थिभिः सह भगवद्गीता अन्ताक्षरी कार्यक्रमः आयोजितः। विद्युत् सदस्यैः अक्षरश्लोक प्रतियोगिता निर्णीता। परिभ्रमसि किं वृथा क्वचन चित्तविश्रम्यताम् स्वयं भवति यद्यथा भवति तत्तथा नान्यथा। धन्यो गृहस्थाश्रमः इति संस्कृतनाटकं प्रसाद भिडे महोदयेन सह अन्यैः कलाकारैः प्रस्तुतं। तदनन्तरं सुश्री आसावरी फड्के इत्यस्याः नृत्य प्रस्तुतिः तथा ज्ञानकुल गुरुकुलस्य छात्राणां गायनम्, अन्ते श्रीहरिमहोदयस्य सङ्गीतप्रस्तुतिः अपि अभवत्। अन्ततः CSL संस्थायाः प्राचार्येण जयदीप महोदयेन आभार प्रदर्शनं कृत्वा कार्यक्रमस्य सफल समापनम् अभवत्। अयं महोत्सवः संस्कृतभाषायाः प्रसाराय तथा संस्कृतेः संवर्धनाय अत्यन्तं प्रेरणादायकः अभवत्। एषः कार्यक्रमः सहस्रमुखेषु संस्कृतम् इत्यस्य आन्दोलनस्य एकः अन्यतमः उपक्रमः आसीत्। वार्तादलं संस्कृतम्।